मुहूर्तः मुहूर्तो अस्तु। दीपराजाय नमः। पशुगुश्च मह्यमावह जीवनं च दिशो दश। ओम ज्योतिष्मतीं त्वा साधयामि ज्योतिष्कृतं त्वा साधयामि ज्योतिर्विदं त्वा साधयामि भास्वतीं त्वा साधयामि ज्वलन्तीं त्वा साधयामि मल्मला भवन्तीं त्वा साधयामि दीप्यमानां त्वा साधयामि रोचमानां त्वा साधयाम्यजस्रां त्वा साधयामि बृहज्ज्योतिषं त्वा साधयामि त्वा साधयामि जाग्रतीं त्वा साधयामि उद्दीप्यस्वजातवेदो भग्नं निरृतिं मम पशुगुश्च मह्यमावह जीवनं च दिशो दश। दीपराजाय नमः। ॐ रं जगज्ज्योतिरूपाय नमः। एते गन्धाक्षतपुष्पधूपदीपोत्तर्याभरणाद्यलङ्काराः सर्वोपचारान् समर्पयामि। दीपराजाय नमः। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। ॐ नमो कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन् यत्नमास्थाय दुःखक्षयकरो भव। ॐ अयं मुहूर्तः सुमुहूर्तो अस्तु। श्रीमन्नारायणं वन्दे यतीश्वरश्रियाजुषम्। ॐ अयं मुहूर्तः सुमुहूर्तो अस्तु। ॐ नमः सदसे नमः सदसस्पतये नमः सखीनां पुरोगानां चक्षुषे नमो दिवे नमः पृथिव्यै। सप्रदशभां मे गोपाय एतसभ्या सभासदः तानिन्द्रियावदः कुरु सर्वमायुरुपासता। सर्वेभ्यः श्रीवैष्णवेभ्यो महाभागवतेभ्यो नमः इति नमस्कारः कुर्यात्। ॐ अशेषेः परिषतु भवत्पादमूले मया समर्पिता इमां सौवर्णीं दक्षिणां यत्किञ्चिदपि यथोक्तदक्षिणामिव स्वीकृत्य अत्रोपविष्टानाम् एतेषां भगवद्भागवताचार्याणां सन्निधौ विज्ञापनं मया क्रियते। क्रियमाणं विज्ञापनमवदानेन श्रूयताम्। भगवतो देवदेवोत्तमस्य ब्रह्माण्डनायकस्य देवदेवस्य जगत्कुटुम्बिनः जगद्रक्षणार्थम् श्री सीता लक्ष्मण हनुमत्समेत श्री रामचंद्र स्वामिनः एवं श्री गोदारंगनाथ स्वामिनः कृपया संकल्पित श्री रामदूत भक्तांजनेय स्वामिनः क्षेत्रपालकस्य मंडल दीक्षा संपूर्णता सिद्ध्यर्थं मंडल अभिषेक कर्मणि नवकलशस्थापन अभिषेकाख्य कर्मणि तन्मध्ये तत्तत् क्रियाकलापाः निर्विघ्नाः निर्वच्छिन्नाश्च भूयासृति भवन्तो महान्तो अनुगृह्णन्तु। मम च एतत्कर्म कर्तुं योग्यता सिद्धिरस्त्वित्यनुगृह्णन्तु भवन्तः इति तैरनुगृहीतः श्वासने उपविश्य। ॐ देवीं वाचमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सा नो उपसुष्टदयितो। अयं मुहूर्तः सुमुहूर्तो अस्तु। प्रवक्तारं वन्दे नारायणं प्रभुं विश्वक्सेनं ददातार्क्ष्यं भरद्वाजं कपिञ्जलं वदिष्ठादिमुनीन् वन्दे पाञ्चरात्रप्रवर्तकान्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्याः पारिषद्याः परशदं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे तेऽङ्घ्रियुगं स्मरामि। यत्र योगेश्वरकृष्णो यत्र पार्थोऽनुग्रहः तत्र श्रीविजयो भूतिर्ध्रुवाणि धर्मधर्मम। कृते सकल कल्याण भाजनं यत्र जायते पुरुषस्तमयं नित्यं व्रजामि शरणं हरिं। सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम्। येषां हृदिस्थो भगवान् मङ्गलाय तनो हरिः। लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः। येषामिन्दीव रक्ष्यामो हृदयस्थो जनार्दनः। दातारं सर्वसम्पदा लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। श्रीलक्ष्मीनारायणाभ्यां नमः। सीतारामाभ्यां नमः। श्री भूनीला समेत श्री श्रीनिवास परब्रह्मणे नमः। भक्तपरिवारेभ्यो नमः। चण्डादिद्वारपालकेभ्यो नमः। चतुर्विंशतिमूर्तिभ्यो नमः। श्री सुदर्शन पाञ्चजन्याभ्यां नमः। पराङ्कुशपरकालयामुनयतिवरादि पूर्वाचार्येभ्यो नमः। सर्वेभ्यः श्रीवैष्णवेभ्यो भागवतेभ्यो नमो नमः इति नमस्कारं कुर्यात्। दर्भान् धारयमानः पवित्रपाणिः प्राणानायम्य आसने विनियोगः। शुभाभ्युदयार्थं च शुभे शोभने मङ्गले मुहूर्ते भरतखण्डे शताब्दे मेरोर्दक्षिणदिग्भागे श्रीरङ्गस्य उत्तरदिक्प्रदेशे कृष्णा गोदावर्योर् मध्यदेशे मुचुकुन्दा नदीतटे समस्तदेवता भगवद्भागवत आचार्यसन्निधौ व्यवहारिकचान्द्रमानेन प्रभवादिषष्ट संवत्सराणां मध्ये स्वस्ति श्री विश्वावसुनाम संवत्सरे उत्तरायणे ग्रीष्म ऋतौ आषाढमासे कृष्णपक्षे अद्य षष्ट्यां शुभदशो वासरः सौम्यवासरे शुभवासरे शुभनक्षत्र शुभयोग शुभकरण एवं गुणविजयविशिष्टायाम् अस्यां शुभतिथौ अस्य श्रीभगवतो देवदेवोत्तमस्य देवदेवस्य जगत्कुटुम्बिनः जगद्रक्षणार्थं लीलया अवतीर्णस्य श्री सीतालक्ष्मण हनुमत्समेत श्री कोदण्डरामचन्द्र स्वामिनः कृपया श्री गोदारङ्गनाथ स्वामिनः अनुग्रहेण श्रीमद्वेदमार्ग प्रतिष्ठापनाचार्याणां प्रवर्तकाचार्याणां श्रीमत्परमहंस परिव्राजकाचार्याणां श्री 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 त्रिदण्डजन श्रीमन्नारायण रामानुजजीयर स्वामिनः श्रीचरणानां मङ्गलाशासनपूर्वकम् अनुष्ठीयमानः यजमानस्य कौशिकगोत्रोद्भवस्य पेद्दम्म पेरु राज्यलक्ष्मी नाम्याः एवं कौशिकगोत्रोद्भवस्य पुरुषोत्तमाचार्यनामधेयस्य सह कुटुम्बानां कौशिकगोत्रोद्भवस्य केशवाचार्यनामधेयस्य सह कुटुम्बानां कौशिकगोत्रोद्भवस्य हरिगोपालाचार्यनामधेयस्य सह कुटुम्बानाम् एवं श्रीवत्सगोत्रोद्भवस्य श्रीवत्सगोत्रोद्भवस्य राजगोपालाचार्यनामधेयस्य अनामिका नाम्नीं सह कुटुम्बानाम् एवं शाण्डिल्यगोत्रोद्भवस्य श्रीनिवासाचार्यनामधेयस्य श्वेता नाम्नीं श्रवणगोत्रोद्भवस्य विनोदनामधेयस्य स्वाति नाम्नीं सह कुटुम्बानाम् एवं कौण्डिन्यगोत्रोद्भवस्य वेदव्यासाचार्यनामधेयस्य तुलसी नाम्नीं सह कुटुम्बानां सह बान्धवानां च कैङ्कर्यपराणाम् एवं विश्वनाथ गारि गोत्रं नाम कौशिकगोत्रोद्भवस्य विश्वनाथ शर्मणः सह कुटुम्बानां सह बान्धवानां च सह कुटुम्बानां सह बान्धवानां च एवं गोत्रोद्भवस्य प्रणं च मातृनाम्नि श्रीमन्नारायणस्य अनुश्रीनाम्नीं सह कुटुम्बानां सह बान्धवानां च एवं सर्वेषाम् अट्लाण्ट निवसितां प्रजानां सर्वेषां प्राणिनां च सम्पूर्ण आरोग्याभिवृद्ध्यर्थम् एवं हनुमत्सन्निधौ कैङ्कर्यपराणां सम्पूर्ण आरोग्याभिवृद्ध्यर्थम् समस्त पालमूरु विष्णुवर्धन रेड्डी नामधेयः रमादेवी नाम्नीं सह कुटुम्बानां श्रीनिधि श्रीवंत रेड्डी नामधेयः सह कुटुम्बानां सह बान्धवानां च यजमानस्य क्षेमस्थैर्यधैर्यवीर्य विजजाभजाजुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्ष चतुर्विध फलपुरुषार्थसिद्ध्यर्थम् आध्यात्मिकादिदैविकादिभौतिकतापत्रे निवारणार्थं राजद्वारे राजमुखे सर्वकार्य दिग्विजयता फलसिद्ध्यर्थं यजमानस्य यक्ष्मनाशन कुष्ठापस्मारादि सकल व्याधि निवृत्त्यर्थं जागृति निद्रा सुषुप्ति अवस्थासु समजनिता सकल दोष निवृत्त्यर्थं मंत्र यंत्र तंत्र प्रयोगादि सकल विध प्रयोग बाधा निवृत्त्यर्थं सकल शत्रु निवारणार्थं सकल शत्रु पलायन सिद्ध्यर्थं सकल शत्रु मित्रत्व सिद्ध्यर्थं केतकीपुर निवास क्षेत्र अभिवृद्ध्यर्थं केतकीपुर निवास स्थिता कार्मिक वर्गाणां पालक वर्गाणाम् अन्योन्य सहायेन उत्तरोत्तराभिवृद्ध्यर्थं शुभ परंपरा फलावाप्त्यर्थं व्यापारे कोटि लाभ शुभ परंपरा फलावाप्त्यर्थं यजमानस्य व्यवस्थिता पालकवर्गाणां पाचकवर्गाणाम् अर्चकवर्गाणां सकलक्षेमस्थैर्य धैर्यवीर्य विजयाभयाजुरारोग्य शुभ परंपरा फलावाप्त्यर्थमनुष्ठीयमानः अद्य क्षेत्रपालक स्थित श्री रामदूत भक्ताञ्जनेय स्वामिनः मण्डलाभिषेक मण्डलाभिषेकाख्यकर्मणि एतत् आराधनकर्मणि श्री पाञ्चरात्र शास्त्र दिव्यागोप्ररिण संभावित नियमेन संभावित द्रव्येण पूर्वाचार्यानुग्रहात् करिष्यमाणः तदादौ शुद्ध्यर्थं वृद्ध्यर्थं अभ्युदयार्थं च येभिः श्रीवैष्णवैर्महाजनैः सह वासुदेव पुण्याह वादनं करिष्ये परिसमाप्त्यर्थं विश्वक्सेनाराधनं करिष्ये तदङ्गपात्रासाधनं च ॐ शन्नो देवीरभिष्टाय आपो भवन्तु पीतये संयोरभिस्रावन्तु नः। आगच्छागच्छागच्छेत्यावाह्य विरजानद्यै नमः। नमः अष्टाक्षर्या सप्तवारम् अभिमन्त्रयेत्। किञ्चित् किञ्चित् जलं निक्षिप्य शेषजलेन पूजा। पवित्रं पवित्रो वा सर्वावस्थां पुण्डरीकाक्षं पुण्डरीकाक्ष पुण्डरीकाक्ष काक्षाय नमः। विश्वक्सेनं चतुर्बाहुं शङ्खचक्रगदाधरम् आसीनं तर्जने हस्तं विश्वक्सेनं तमाश्रये। स विश्वक्सेनान्नयन्ति योऽस्मान् द्वेष्टियं च वयं दुष्मः स विश्वक्सेनाभिमृजदावे। वेत्रहस्ताय धीमहि तन्नः शान्तः प्रचोदयात्। ॐ भूः विश्वक्सेनमावाहयामि। ओगुं शुभः विश्वक्सेनमावाहयामि। ॐ भूर्भुवस्वः विश्वक्सेनमावाहयामि। सपरिवाराय विश्वक्सेनाय नमः। प्रणामा स्वागता प्रतिमा स्थापना अभिमुखीकरणमुद्रा प्रदर्श्य ॐ हृदयाय नमः। ॐ हृदये स्वाहा। ॐ निकाय ॐ ध्वजाय हुं ॐ नेत्राभ्यां वषट् अस्त्राय पट्। विश्वक्सेन मुद्रां दर्शये। सपरिवाराय श्रीमते विश्वक्सेनाय नमः। हस्तयोः अर्घ्यं समर्पयामि। पादयोः पाद्यं समर्पयामि। तिरुमुखमण्डले शुद्धाचमनीयं समर्पयामि। विश्वक्सेनाय नमः। औपचारिकेन स्नानं समर्पयामि। ॐ आपो हिष्ठामयो भुवस्तानवोर्जे ददादनामहेरणाय चक्रते योगश्रीमतमोरदत्तस्य बाधय विशदेरिवमादरः तस्मारङ्गवामवो यस्य जन्मदा आपो जनयदातः। स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि। उत्तरार्धे अक्षतां समर्पयामि। उत्तरीयार्धे अक्षतां समर्पयामि। दिव्य श्रीचन्दनं समर्पयामि। ॐ गन्धद्वारा अनुरादर्शानित्यपुष्टाङ्गरीषिणे एमेश्वरे एं सर्वभूतानां तामिहोपक्वये श्रियम्। कुङ्कुमादिसुगन्धपरिमलद्रव्यं समर्पयामि। ॐ सपरिवाराय श्रीमते विश्वक्सेनाय नमः। पुष्पैः पूजयामि। ॐ श्रीमते नमः। ॐ सरस्वत्या समेताय नमः। ॐ सेनेशाय नमः। ॐ सर्वपालकाय नमः। ॐ मणिकुण्डलधराय नमः। काञ्चनभूषणाय नमः। ॐ हरिप्रियाय नमः। ॐ सर्वशास्त्रार्थतत्त्वज्ञाय नमः। अभीष्टफलप्रदाय नमः। सपरिवाराय सूत्रवत्या समेताय श्रीमते विश्वक्सेनाय नमः। पादारविन्दयोः नानाविध परिमलपत्रपुष्पाणि समर्पयामि। धूपमाघ्रापयामि। ॐ मूर्धानन्दिवो अरतिं श्रियामा परिपादया सम्राजं च विराजं च विश्वैर्याजना गृहे लक्ष्मीराष्ट्रस्य जामुखे धयामा जलाध्यक्षं करोमि। दिव्यरक्षां धारयामि। नमस्करोमि। बोल विश्वक्सेन भगवान की जय। अनजा ध्यान वाहनादि षोडशोपचार पूजज आवाहिता श्री विश्वक्सेनः सुप्रीतः सुप्रसन्नो वरदो भवतु। उत्तरे शुभकर्मण्यविघ्नमस्तुति भवन्तो महान्तो अनुगृह्णन्तु। ॐ यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्नदेहनागं महिमानः सजन्ते यत्र पूर्वे शोभनार्थे क्षेमाय पुनरागमनाय च विश्वक्सेन प्रसादं भगवत्पादमूले समर्प्य यजमानस्य शिरसा गृह्णन्तु। सहस्रपरमा देवी शतमूला शताङ्कुरा सर्वगुं हरतु मे पापं दूर्वादुस्वप्ननाशने। अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरा जलदाधारयिष्यामि रक्षत्वमां पदे सुवादा परिवीत आगात् संश्रेयान् भवति जायमानः। ग्रीष्मो हेमन्त उदनो वसन्तः शरद्वर्षाः सुविदन्नोऽस्तु तेषामृतो नागं शतशारदानान्निवाद येषाम्। ॐ त्राता रवीन्द्रमविता रवीन्द्रगुं हवे हवे सुहवगुं सूरमिन्द्रं हुमेन चक्रं पुरुहोतमिन्द्रग् स्वस्ति नो मघवा। अस्मिन् कलशे ॐ मल्यमाल ॐ शोषणदाहनप्लावनादिभिर्विशोध्य दुरभिमुद्रयामृतीकृत्य तत्र योगपीठं परिकल्प्य ॐ पं पद्माय नमः योगपीठं परिकल्पयेत्। मदनुग्रहकाम्यया उद्यतावतार इह विपदमन्त्रसिद्धिदमन्त्रशरीर ॐ नमो नमः। ॐ रं सहस्रारहुं पट भगवन् सुदर्शनागच्छागच्छागच्छेत्यावाक्या महाज्वालाय धीमहि तन्नश्चक्रः प्रचोदयात्। सुदर्शनाय नमः चक्रराजाय नमः ध्यायामि आवाहयामि। सुदर्शनाय नमः चक्रराजाय नमः प्रणाम स्वागत प्रतिमस्थापना अभिमुखीकरणमुद्रा प्रदर्श्य ॐ आचक्राय नमः ॐ विचक्राय नमः ॐ सुचक्राय नमः ॐ ज्योतिचक्राय नमः चक्राय नमः महासुदर्शनचक्राय नमः अस्त्राय पटु ॐ सुदर्शनाय विद्महे महाज्वालाय धीमहि तन्नश्चक्रः प्रचोदयात्। सुदर्शनाय नमः हस्तयोः अर्घ्यं समर्पयामि। पादयोः पाद्यं समर्पयामि। समर्पयामि। तिरुमुखमण्डले शुद्ध आचमनीयं समर्पयामि। स्नपयामि दच्छंयोरावृणीमहे गातुं यज्ञपतये स्वस्तिर्मानुषेभ्यः शन्नोऽस्तु द्विपदे। ॐ शान्ति शान्ति शान्ति। अनन्तरं शुद्ध आचमनीयं समर्पयामि। वस्त्रार्धम् उपवीतार्धम् अक्षतान् समर्पयामि। दिव्यश्रीचन्दनं समर्पयामि। कुङ्कुमादिविलेपनं समर्पयामि। पुष्पैः पूजयामि। आचक्राय नमः। ॐ सुचक्राय नमः। ॐ ज्वालाचक्राय नमः। ॐ प्रतिभटश्रेणिभीषणाय नमः। ॐ जनिभयस्थानतारणाय नमः। ॐ निखिलदुष्कर्मकर्षणाय नमः। ॐ जय जय श्री सुदर्शनाय नमः। पादारविन्दयोः नानाविध परिमलपत्रपुष्पाणि समर्पयामि। धूपमाघ्रापयामि। ॐ मूर्धीपं कविगुं सम्राजमतिथिञ्जनानामासन्नापात्रं जनयन्त देवाः। दीपं सन्दर्शयामि। धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि। भागशः फलानि निवेदयामि। प्रोक्ष्य परिशिष्य सुरभिमुद्रियामृतीकृत्या ॐ देवस्य त्वादविदपृथिवेष्णोर्बाहुभ्यां भूष्णो हस्ताभ्यां निरवपन् गृहान् स्वाहा। मध्ये मध्ये पानीयं समर्पयामि। हस्तौ प्रक्षालयामि। पादौ प्रक्षालयामि। ताम्बूलं समर्पयामि। सुवर्णमन्त्रपुष्पदक्षिणान् समर्पयामि। मङ्गलनीराजनदीपं सन्दर्शयामि। मोदिरात्रमुत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य नित्यै सर्वमेव तेनाप्नोति सर्वं जयति। नारायणाय धीमहि तन्नश्चक्रः प्रचोदयात्। ॐ सुदर्शनाय विद्महे महाज्वालाय धीमहि ध्यानावाहनादिषोडशोपचारपूजया आवाहित श्री सुदर्शनः सुप्रीतः सुप्रसन्नो वरदो भवतु। उत्तरे शुभकर्मण्यविघ्नमस्तु भवन्तो महान्तो अनुगृह्णन्तु। उत्तरे शुभकर्मण्यविघ्नमस्तु तथास्तु। कुम्भस्य चतुर्दिक्षु भगवतो बलेन भगवतो वीर्येण भगवतस्तेजसा भगवतः कर्मणा भगवतः कर्म करिष्यामि। भगवानेव स्वनीयाम्य स्वरूपस्थिति प्रवृत्ति स्वदेशदैकरतेन स्वार्धस्वकर्तृभावेन स्वकीय स्वात्मानं स्वयमेव प्रीतं कारयितुम् उपक्रमते। ॐ भगवान् पवित्रम्। ॐ वासुदेवः पवित्रम्। पादोदकं पवित्रम्। पुण्याहमस्तु। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। एकपदी द्विपदी त्रिपदी चतुष्पद्यपदी श्रीः पद्यते नमस्ते तुरीयाय दर्शिताय पदाय परोजते दापदो मा प्रापदो एष सापराप्रतिः तत्परं ब्रह्म एष तत्परमात्मा सर्वविदः सर्वज्ञः सर्वेश्वरः सर्वदर्शी निर्दोषः निरवशिष्टः भगवान् दीर्घायुरस्तु दीर्घायुषं भगवान् वासुदेवः करोति। शिवं पानीयमस्तु शिवं पानीयं भगवान् अक्षतैरक्षतं चास्तु अक्षतपरं कुशलं भगवान् वासुदेवः करोति। सुमनतः सोमनस्यमस्तु सोमनस्यं भगवान् वासुदेवः करोति। ॐ भगवान् शङ्कर्षणो वर्धताम्। ॐ भगवान् अनिरुद्धो वर्धताम्। ॐ भगवान् सत्यो वर्धताम्। अच्युतो वर्धताम्। भगवान् अनन्तो वर्धताम्। भगवान् वासुदेवः प्रीयताम्। भगवान् प्रीयताम्। भगवान् प्रद्युम्न प्रीयताम्। भगवान् अनिरुद्धः प्रीयताम्। भगवान् पुरुष प्रीयताम्। भगवान् सत्य प्रीयताम्। भगवान् अच्युत प्रीयताम्। भगवान् अनन्त प्रीयताम्। भगवान् वासुदेवः शान्तिरस्तु। भगवान् शङ्कर्षणः शान्तिरस्तु। ॐ भगवान् प्रद्युम्नः शान्तिरस्तु। भगवान् अनिरुद्धः शान्तिरस्तु। ॐ भगवान् पुरुषः शान्तिरस्तु। ॐ भगवान् सत्यः शान्तिरस्तु। ॐ भगवान् अच्युतः शान्तिरस्तु। ॐ भगवान् अनन्तः शान्तिरस्तु। इत्युक्त्वा शुद्धिमन्त्रान् वाचयेत् शुद्धयेस्तु परो देवो वासुदेवोऽस्तु शुद्धये शुद्धयेस्तु प्रद्युम्नश्चास्तु अनिरुद्धः केशवश्च श्रीमन्नारायणस्तदा माधवः शुद्धये चास्तु गोविन्दः शुद्धये तथा एकायनं प्रोक्तं पुण्याहं दीक्षितोत्तमं वाचयित्वा प्रोक्षयेत् वाचयित्वा एवं सङ्कल्पिता श्रीरङ्गनाथस्वामिनः दिव्यचरणसन्निधौ क्षेत्रपालकस्य श्रीरामदूतभक्ताञ्जनेयस्वामिनः विशेषप्रतिष्ठा महोत्सवानन्तरं मण्डल दीक्ष सम्पूर्णतासिद्ध्यर्थं नवकलशस्नपटाभिषेकाराधना कर्मण पुण्याहं भवन्तो ब्रुवन्तो पुण्याहं कर्मणोऽस्तु पुण्याहं कर्मणोऽस्तु पुण्याहं कर्मणोऽस्तु। ॐ यत्पुण्यं नक्षत्रं तद्वत्कुर्वेदोपव्युषं यथा वै सूर्य उदेति अथ नक्षत्रं नैति यावति तत्र सूर्यो गच्छेत् यत्र जगन्यं पश्येत् पुण्याह एव कुरुते। श्री क्षेत्रपाल रामदूतभक्ताञ्जनेयस्वामिनः दिव्यचरणसन्निधौ संकल्पिता नवकलश मण्डल दीक्षया नवकलशस्थपन अभिषेक आराधन कर्मणः स्वस्ति भवन्तो ब्रुवन्तु। कर्मणे स्वस्ति, कर्मणे स्वस्ति, कर्मणे स्वस्ति। स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। एवं श्रीरङ्गनाथस्वामिनः दिव्यजनसन्निधौ संकल्पिता नवकलशस्नपन अभिषेक आराधन कर्मणः रुद्धिं भवन्तो ब्रुवन्तु। कर्मरुध्यतां, कर्मरुध्यतां, कर्मरुध्यतां। वृद्ध्यात्महव्यै नमदो पदद्या मित्रं देवं मित्रधेयन्नोऽस्तु अनुराधानवर्धयन्तः चिरञ्जीवेम शरदस्वीराः। ओम भुवः ओम सुवः ओम महः ओम जनः अवृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगादभेषजं शन्नो अस्तु द्विपदये। ॐ शान्ति शान्ति शान्ति। ॐ भद्रं कर्णे विशृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ पृथिवी शान्ता साग्निना शान्ता सामे शान्ता शतकं शमयतु अन्तरिक्षगुं शान्तं तद्वाजिना शान्तं तन्मे शान्तगुं शतकं शमयतो द्योः शान्ता साहित्येन शान्ता सामे शान्ता शतकं शमयतु पृथिवी शान्तिरन्तरिक्षगुं शान्तिर्द्योः शान्तिर्दिशः शान्तिरवान्तरदिशः शान्तिरग्निः शान्तिर्वायुः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरजा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः। शान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः। ॐ शान्तिः शान्तिः शान्तिः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ॐ आभिर्गेर्भिर्यततो नवो नमाप्याय हरिवो वर्धमानः स्तोतृभ्यो महि गोत्रारुजासि भूयिष्ठभाजो अधते स्याम ब्रह्म प्रावादिष्मतन्नो माहाति। ॐ शान्तिः शान्तिः शान्तिः। ॐ सन्त्वा सिञ्चामि यजुषा प्रजामायुर्धनं च। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ साधकहस्ताद्दर्भान् गृहीत्वा तान् करकोपरिविन्यस्य साक्षरवर्गपात्रं करकवामपार्श्वे करकजलम् अर्घ्यजले सिञ्चन् प्रणवेन कुम्भमुत्थाप्य। ॐ अस्मिन्नु महाकुम्भजलेन शान्तिरस्तु अथ शान्तिरस्तु अथ शान्तिरस्तु तुष्टिरस्तु पुष्टिरस्तु बुद्धिरस्तु वृद्धिरस्तु ईशान्यां बहिर्देशे चन्द्रजनमस्तु आग्नेयां यत्पापं तत्सर्वमस्तु सर्वाः सम्पदस्तु सर्वशोभनमस्तु। ॐ शतधारं वासुदेवो मार्जेता दक्षिणस्यां मार्जेता प्रतीक्ष्यां प्रद्युम्नो मार्जेता मार्जेता ऊर्ध्वायां गदाधरो महापुरुषो मार्जेता वैष्णवेभ्यः नानागोत्रेभ्यः नानानामभ्यः स्वस्ति वासुदेव पुण्याः वाचन मन्त्रजपदक्षिणां यजमानस्य मनसोत्साहः परिमितहिरण्यं तुभ्यमहं सम्प्रदते न मम मनसा अस्त्रमन्त्रं जपेत् सर्वसंभारादीन् च प्रोक्षयेत्। भारादींश्च एवं नूतनमण्डपैः सर्वत्र प्रोक्षयेत्। ॐ येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्य पुनन्तु मां प्राजापत्यं पवित्रं ब्रह्म पुनीमहे इन्द्रस्वनीति सह मा पुनातु सोमस्वस्यावरुणः समीक्ष्या यमो राजा प्रवृणाभिः पुनातु मा जातवेदामूर्जयन्त्या पुनातु। ॐ शान्तिः शान्तिः शान्तिः। ओम त्रिविक्रमाय नमः, ओम वामनाय नमः, ओम श्रीधराय नमः, ओम हृषीकेशाय नमः, ओम पद्मनाभाय नमः, ओम दामोदराय नमः। पूर्वोच्चरदेवं विशेषायाम् अस्यां शुभतिथौ यजमानस्य विश्वनाथ शर्मणः। ఒకటి మీరు కవర్ ఖాళీ చేసిండ్రు, ఒకటి వేసేసేయండి పూలమాలలో. విద్యానుగ్రహ సిద్ధి ద్వారా సకల కార్యేషు దిగ్విజయత ఫల సిద్ధ్యర్థం భగవద్ భాగవతాచార్య నిత్య కైంకర్య ప్రాప్త్యర్థం. శ్రీ రామదూత స్వామినః మండల దీక్షా సమయే స్వాచార్య శ్రీహస్తేన తిరుమంజనాఖ్యం కర్మ కరిష్యే. ఓం హిరణ్యగర్భः సమవర్తత అగ్రే భూతస్య జాతః పదిరేక ఆసీత్ సదాధార పృథివీంద్యాముతే మాం కస్మై దేవాయ హవిషా విధేమ. హిరణ్యగర్భగర్భస్థం హేమ బీజం విభావసోః అనంతపుణ్యఫలదం అధశాంతిం ప్రయచ్ఛ మే. ఓం మమ ఆగ్నే వర్చో విహవేశ్వస్తు వయం ద్వేంధానాస్తనువం పుషేమ మహ్యన్నమంతాం ప్రదిశశ్చ దస్రస్త్వయాధ్యక్షేణ పృతనా జయేమ. మమ దేవా విహవే సంతు సర్వ ఇంద్రావంతో మరుతో విష్ణురగ్నిః మమ అంతరిక్షమరుగమస్తు మహ్యం బాధః పవదాంకామే అస్మిన్ మయి దేవా ద్రవిణమాయుజంతాం మయి దేవహూతిః దైవ్యా హోతారావనజంత పూర్వేరిష్టాస్యామదనుపాసు వీరాः మహ్యం యజంతు మమ యాని హవ్యాకోతిः సత్యా మనసో మే అస్తు ఏనో మాని. सौभाग्यमस्ये दत्त्वा याधा त्वं विपरेतन। ॐ आयने ते परायणे दूर्वा आरोहन्तु पुष्पिणीः कृताश्च पुण्डरीकानि समुद्रस्य गृहा इमे सङ्कल्पम्। ॐ हरिसत्तमा हनुमन् हनुमन् यत्नमास्थाय नमास्थाय दुःखक्षयकरो भव क्षयकरो भव मनोजवं मारुततुल्यवेगम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यम् वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शिरसा नमामि। श्रीरामदूतं शिरसा नमामि। ॐ नमो भगवते वायुनन्दनाय नमः। जय हनुमान की जय। राजा रामचंद्र महाराज के। पुनन्तु ब्रह्मणस्पतिर्ब्रह्मभूता पुनातु माम् परमं पदगुं सदा पश्यन्ति सूरयः दिवेव चक्षुराततम्। ॐ हरिमर्कटमर्कटाय नमः। ॐ पन्यवो जागृवागुं सस्समिन्धते विष्णोर्यत्परमं पदम्। संसृष्टं धनामुभयं समाकृतमस्मभ्यं दत्तामरूरश्च मन्युः धियं दधानाहृदायेषु शत्रावपराजितासो अपनिलायन्ताम्। ॐ धन्वानागा धन्वानाजिञ्जाये मधन्वाना तीव्राः समदोजयेम। धनुःशत्रोरपकामं कृणोति धन्वाना सर्वा प्रदिशो जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्रण आयोगं। ॐ आपोहिष्ठामयो भुवस्तानपूर्जे दधातन महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथ आपो जनयथा घृते श्रितो घृतमवस्य धाम अनुष्वधमावहमादयस्व स्वाहा घृतं वृषभवक्षीहम्। तच्छर्करावं शर्करत्वं वज्रो वै शर्कराः अग्निर्यच्छर्कराभिरग्निं परिमिनोति वज्रेणैवास्मै पशून् परिगृह्णाति। शुक्रमसि ज्योतिरसि तेजोऽसि देवो वः सवितोत्पुनात्वच्छिद्रेण पवित्रेण वसोः सूर्यस्य रश्मिभिः। शूद्रं तमसे तस्करं नारकाय वीरहनम् आत्मने क्लीबम् आक्रयाय योगो कामाय पुग्गुश्चलो गीताय सूतम् वृत्ताय शैलोषम् धर्माय सभाचरम् नर्माय रेभम् हसाय राम। श्रीराम जय राम जय जय राम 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 श्रीराम जय राम जय जय राम। అందరూ కూడా వేయండి। జై బోల్ పవన సుత హనుమానికి, పవన సుత హనుమానికి, పవన సుత హనుమానికి, రాజా రామచంద్ర మహారాజ్ కి, రాజా రామచంద్ర మహారాజ్ కి, రాజా రామచంద్ర మహారాజ్ కి, సీతామాయి కి, సీతామాయి కి, సీతామాయి కి, లక్ష్మణ స్వామికి, లక్ష్మణ స్వామికి, లక్ష్మణ స్వామికి, పవన సుత హనుమానికి, పవన సుత హనుమానికి, పవన సుత హనుమానికి, భాష్యకార రామానుజ స్వామి మహారాజ్ కి, భాష్యకార రామానుజ స్వామి మహారాజ్ కి, భాష్యకార రామానుజ స్వామి మహారాజ్ కి, కేతకీపుర వరద గోవింద గోవింద. అభిపాలితః దాసోహం కోసలేంద్రస్య రామస్య క్లిష్టకర్మణ హనుమాన్ శత్రుసైన్యానాం నిహంతా మారుతాత్మజః న రావణ సహస్రం మే యుద్ధే ప్రతిబలం భవేత్. శిలాభిస్తు ప్రహరతః పాదపైశ్చ సహస్రశः అర్థయిత్వా పురీం లంకాం అభివాద్య చ మైథిలీం సమృద్ధార్థో గమిష్యామి. బోల్ పవన సుత హనుమానికి. పురుష ఏవేదకం సర్వం ఉదామృతత్వస్యేషానః ఏతావానస్య మహిమా ఆదోస్య విశ్వభూతాని త్రిపాదోర్ధ్వబుధేత్ పురుషః. చక్రామద్ తస్మాత్ విరాడజాయత జాతో అత్యరిచ్యత యత్పురుషేణ హవిషా సంతో అస్యాసీదాద్యో సప్తాస్యాసన్ పరిధయः దేవా యజ్ఞం తన్వానాः యజ్ఞం పరేణి ప్రోక్తన్న తేన దేవా యజంత తస్మాత్ యజ్ఞాత్ సర్వభూతః. యోగస్తాగశ్చక్రే వాయవ్యాన్. तस्मात् यज्ञात् सर्वभुतः छन्दागोजग्निरे तस्मात् तस्मादश्वा अजायन्त भावो जग्निरे तस्मात् यत्पुरुषं व्यदधुः मुखं किमस्य कौ बाहू ब्राह्मणोऽस्य मुखमासीत् पुरो तदस्य यद्वैश्यः चन्द्रमामनसो जातः दुष्टग्रह निवारण शत्रून् संहार मां रक्ष श्रियं दापय मे प्रभो। ॐ हरिः ॐ सर्वं श्रीकृष्णार्पणमस्तु। आञ्जनेय वरद गोविन्द गोविन्द आञ्जनेय वरद गोविन्द। दिशाम्यहम् आरात्ते अग्निरस्वारात् परशुरस्वते स्वाभिवर्गदुस्वस्तिवे सुवनस्पते। नमः ओम अमराय नमः ओम शिवधर्म प्रतिष्ठात्रे नमः ओम रामेष्टाय नमः ओम फल्गुनप्रियाय नमः ओम गोष्पदीकृतवाराशये नमः ओम पूर्णकामाय नमः ओम धरापतये नमः ओम रक्षोघ्नाय नमः ओम पुण्डरीकाक्षाय नमः ओम शरणागतवत्सलाय नमः ओम जानकी प्राणदात्रे नमः ओम रक्षः प्राणापहारकाय नमः ओम पूर्णाय नमः ओम सत्याय नमः वैतवादये नमः दिवाकर समप्रभाय नमः द्रोणहर्त्रे नमः शक्तिनेत्रे नमः ओम शक्तिराक्षसमारकाय नमः ओम अक्षघ्नाय नमः ओम रामदूताय नमः ओम शाकिनी जीविताहराय नमः ओम बुभोकारहतारातये नमः ओम गर्भपर्वतमर्दनाय नमः ओम हेतवे नमः ओम अहेतवे नमः ओम प्रांसवे नमः ओम विश्वकर्त्रे नमः ओम जगद्गुरवे नमः ओम जगन्नाथाय नमः ओम जगन्नेत्रे नमः ओम जगदीशाय नमः ओम जनेश्वराय नमः ओम जगत्श्रिताय नमः ओम हरये नमः ओम श्रीशाय नमः ओम गरुडस्मय भञ्जकाय नमः ओम पार्थध्वजाय ओम नमः वायुपुत्राय नमः ओम शतपुच्छाय नमः ओम मितप्रभाय नमः ब्रह्मपुच्छाय नमः परब्रह्मपुच्छाय नमः रामेष्टकारकाय नमः सुग्रीवादियुताय नमः ज्ञानिने नमः वानराय नमः वानरेश्वराय नमः कल्पस्थायिने नमः चिरञ्जीविने नमः प्रसन्नाय नमः सदाशिवाय नमः ओम सद्गतये नमः सन्मतये नमः भुक्तिमुक्तिदाय नमः कीर्तिदायकाय नमः कीर्तये नमः कीर्तिप्रदाय नमः ओम समुद्राय नमः ओम श्रीप्रदाय नमः ओम शिवाय नमः उदधिक्रमाणाय नमः देवाय नमः संसार भयनाशनाय नमः नमः ओम विश्वभावनाय नमः ओम विश्वभोक्त्रे नमः मारग्नाय नमः ब्रह्मचारिणे नमः जितेन्द्रियाय नमः भूर्तकाय नमः लाङ्गुलिने नमः मालिने नमः लाङ्गूलाहतराक्षसाय नमः ओम समीरतनुजाय नमः ओम वीराय नमः वीरमाराय नमः जयप्रदाय नमः जगन्मंगलदायकाय नमः पुण्याय नमः पुण्यश्रवणकीर्तनाय नमः पुण्यकीर्तये नमः पुण्यगीताय नमः जगत्पावन पावनाय नमः देवेशाय नमः अमितरोम्ने नमः रामते नमः धात्रे नमः ओम कर्त्रे नमः जगत्प्रभवे नमः नगरग्रामपालाय नमः शुद्धाय नमः बुद्धाय नमः निरन्तराय नमः निरञ्जनाय नमः निर्विकल्पाय नमः गुणातीताय नमः भयङ्कराय नमः हनुमते नमः दुराराध्याय नमः तपसाध्याय नमः महेश्वराय नमः जानकी घनशोकोत्थतापहर्त्रे नमः पराशराय नमः वाङ्मयाय नमः सदासद्रूपाय नमः कारणाय नमः प्रभुदेवपराय नमः भाग्यदाय नमः निर्मलाय नमः नेत्रे नमः पुच्छलङ्काविदाहकाय नमः पुच्छबद्धाय नमः यातुदानाय नमः यातुदानपुरिप्रियाय नमः छायापहारिणे नमः भूतेशाय नमः लोकेशाय नमः सद्गतिप्रदाय नमः प्रवङ्गमेश्वराय नमः क्रोधाय नमः क्रोधसंरक्तरोचनाय नमः क्रोधहर्त्रे नमः तापहर्त्रे नमः ओम भक्ताभयवरप्रदाय नमः भक्तानुकम्पिने नमः विश्वेशाय नमः पुरोहोताय नमः पुरन्दराय नमः अग्नजे नमः विभावसवे नमः भास्वते नमः यमाय नमः नैऋतये नमः वरुणाय नमः वायुगतिमते नमः वायवे नमः कुबेराय नमः ईश्वराय नमः ओम रवये नमः चन्द्राय नमः कुजाय नमः सौम्याय नमः गुरवे नमः ओम काव्याय नमः जनेश्वराय नमः राहवे नमः केतवे नमः व्रते नमः ओम दात्रे नमः धात्रे नमः वर्त्रे नमः समीरजाय नमः ओम शकीकृत देवारये नमः दैत्यारये नमः नमः ऋतुत्रयाराय नमः सूक्ष्माय नमः ओम स्थूलाय नमः सर्वगतये नमः पुंसे नमः अपस्मारहराय नमः ओम स्मर्त्रे नमः ओम श्रुतये नमः ओम गाथाय नमः ओम स्मृतये नमः मनवे नमः स्वर्गद्वाराय नमः ओम प्रजाद्वाराय नमः मोक्षद्वाराय नमः यतीश्वर क्षेत्रद्रष्टा भाष्यकर्ता रामानुज रामानुज रामानुज। పట్టుకును ఇటువైపు రండి. ఓం రాజాధిరాజాయ పృథగ్యశాయినే నమో వయం why శ్రవణాయ కుర్మహే సమే కామాన్ కామకామాయ మహ్యం కామేశ్వరో why శ్రవణో దదాతు కుబేరాయ why శ్రవణాయ. सप्तैकपुरुषाय नमः सप्तहोत्राय नमः स्वराश्रयाय नमः सप्तसामोपगीताय नमः सप्तपातालसंश्रयाय नमः सप्तछन्दोनिधये नमः सप्तछन्दाय नमः सप्तजनाश्रयाय नमः मेधागाय नमः इच्छिदाय नमः शोकारिणे नमः दौर्भाग्यनाशनाय नमः सर्ववश्यकराय नमः गर्भदोषघ्ने नमः पुत्रपौत्र जय राम श्रीराम जय राम जय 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 जय राम जय जय राम श्रीराम जय राम जय जय राम श्रीराम जय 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 राम श्रीराम जय राम जय जय राम श्रीराम जय राम जय जय राम विजयनायकाय विश्वचन्द्राय नमः रत्नकुण्डलदीप्तिमते नमः दत्तारप्रमाण शिखोज्ज्वलाय नमः गन्धर्वविद्यातत्त्वज्ञाय नमः महाबलपराक्रमाय नमः काराग्रहविमोक्त्रे नमः शृङ्खलाबन्धमोचकाय नमः सकरोद्धारकाय नमः प्राज्ञाय नमः रामदूताय नमः वानराय नमः प्रतापवते नमः केसरीताय नमः सीतारोधनिवारकाय नमः जनागर्भसम्भूताय नमः बालात्मसंसारणाय नमः विभीषणप्रियकराय नमः दशग्रीवपुरान्तकाय नमः लक्ष्मणप्राणदात्रे नमः वज्रकायाय नमः महाज्योति।